आया जय जगन्नाथ हरि बोला हरि हरि बोला हरि हरि बोला हरि हरि बोला हरि बोला हरि हरि बोला हरि बोला हरि हरि बोला हरि हरि बोला श्री गुरुभ्यो नमः हरिः ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वेस्मारं भगारेषु त्रयस्त्रिभुवनेश्वराः देवार्धि सम्पूर्णां सिद्धे वन्दे सारजनार्दनः वन्देऽहं मङ्गलात्मानं भासदवं वेदविग्रहं याज्ञवल्क्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः जितेन्द्रियं जितक्रोधः सदा ध्यानपरायणः आनन्दं निलयं वन्दे योगानन्दमुनीश्वरः वेदान्तवेद्यं सकलादवैद्यं दयासुधा सिन्धुरनन्तरूपं वन्दे श्रीशारदां देवी विष्मादि पञ्चदेवताः गुरुं च रामचन्द्रं च वासुदेवविधानकं वेदशिव शिवो वेदो साग्रे वरमौक्ति हरि बोला हरि हरि बोला हरि हरि बोला सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्री परिवेष्टिता व्ययते गोपालचूडामणिः शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरोहक्षणं शहारवक्षं स्थलकौस्तुभाश्रियं नमामि विष्णु शिरसाश्चतुर्भुजं नीलाद्रिनाथं जगतां मधीशं चिदं स्वरूपं सररीकनाथं श्रीनीलगोत्राधिपतिवरेण्य सुरेन्द्रवन्द्यं प्रणतोऽस्मि नित्यम् ॐ हरिः ॐ आनो भद्राः क्रतवो यन्तो विस्मातो नवधासो अपरिताश अर्विदः देवानो यथा सादामिदवृधे असन्नप्रायवो रक्षितारो दिवे दिवे देवानां भद्रासो मातर्रोजो यतां देवानाकोरातिरभिनो निवर्ततां देवानागो सख्यामुपसे देमा वयं देवाना शृण्वन्तं निस्न्यायो मम कमीसानं जगत सस्तो सस्पातं वर्तिमिय स्वस्ति नस्तार्क्ष्यो आरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ